श्रीनगरे सैन्यसुरक्षाबलैः आतङ्कवादिनां लक्ष्यं ध्वस्तं कृतम्। जैशे मोहम्मद इति गुल्मस्य 4 आतङ्किनः निगडिताः। प्रभूतमात्रायां शस्त्राणि तत्र अवाप्तानि। भाजपादलस्य केन्द्रीय निर्वाचन समितेः उपवेशने उत्तरप्रदेशं समेत्य अनेक राज्येभ्यः प्रत्याशिनामसु अभवत् चर्चा। प्रथमचरणस्य अवशिष्टेभ्यः 3 आसनेभ्यः अद्य भवेत् नामोद्घोषणम्। तत्रैव कांग्रेसदलेन चतुर्थसूच्यां प्रकाशितानि 46 प्रत्याशिनां नामानि। मद्यनीतिगत भ्रष्टाचार प्रकरणे निगडितस्य अरविंद केजरीवालस्य समस्या संवृद्धा। दिल्ली स्थितेन उच्च न्यायालयेन निगडन परिपृच्छामालक्ष्य समाह्वानपरां याचिकां शीघ्रं श्रोतुं निराकृतम्। अपरत्र एतस्मिन्नेव प्रकरणे मार्च मासस्य 26 दिनं यावत् के कवितायाः निग्रहणं विवृद्धम्। विदेशमन्त्री डॉक्टर एस जयशंकरः सिंगापुरदेशे पाकिस्तानं भृशं तर्जितवान्। उक्तवान् प्रायोजितातङ्कवादं भारतम् अधुना नैव सहते। चीनदेशाय अपि दत्तः कठोर सन्देशः। रशिया देशस्य सुरक्षा समवायैः 11 जनाः निगडिताः। ह्यः दुरापादिते आतङ्क्याक्रमणे मृतकानां संख्या अभिवर्ध्य 33,100 अभवत्। तत्रैव 7,100 जनाः सन्ति व्रणिताः। यूक्रेन देशेन कथितं नास्ति एतत् अस्मत्कृत्यम्। निखिले विश्वे अद्य आचर्यते विश्व यक्ष्मा दिवसः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः भारतं यक्ष्मा रोगमुक्तं विधातुं कार्याचरणाय सर्वान् प्रेरितवती। अखिले देशे होलिकोत्सवस्य उत्साहः। अद्य भवेत् होलिकादहनम्। रक्षामन्त्री राजनाथ सिंहः 20,000 फुट् मिते सियाचीनस्य उच्चस्थले सैनिकैः सह आचरेत् होलिकोत्सवम्। IPL इत्येतस्यां प्रथितायां क्रिकेट क्रीडा प्रतियोगितायाम् अद्य राजस्थान लखनऊ दले सम्मुखे स्याताम्। अथ अद्य एव द्वितीया स्पर्धा गुजरात मुम्बई दलयोः मध्ये स्यात् क्रीडिता। ह्यः रोमाञ्चपूर्णे संघट्टे KKR इत्येतेन दलेन सनराइजर्स हैदराबाद इत्येतत् दलं 4 धावनाङ्कैः पराजितम्। अभिवादये, अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। नवदिल्ली स्थिते भाजपा मुख्यालये दलस्य केन्द्रीय निर्वाचन समितेः उपवेशनं ह्यः विलम्बरात्रिं यावत् प्राचलत्। प्रधानमन्त्री नरेन्द्र मोदी, भाजपा दलाध्यक्षः JP नड्डा, गृहमन्त्री अमित शाहः, निर्वाचन समितेः अन्य नेतारः तथा च राज्येभ्यः दलस्य पदाधिकारिणः एतस्मिन् उपवेशने सहभागितां कृतवन्तः। उत्तरप्रदेशं समेत्य अन्य राज्यानां लोकसभासनेभ्यः प्रत्याशिनामसु विमर्शः तत्र जातः। अद्य तावत् कतिपयानां प्रत्याशिनां नामानि उद्घोषयेत् भाजपादलम्। एतदतिरिच्य कांग्रेसदलेन तावत् चतुर्थसूच्यां 46 प्रत्याशिनां नामानि प्रकाशितानि सन्ति। दिल्ल्याः मुख्यमन्त्रिणः अरविंद केजरीवालस्य निगडनानन्तरम् आम आदमी पार्टी भाजपा इत्येते दले परस्परम् आक्षेपव्यवहारे संलग्ने दृश्येते। आप इत्येतत् दलम् एकत्र तु निगडन विरुद्धं प्रदर्शने रतमस्ति। अथ भाजपा इत्येतत् दलं भ्रष्टाचार विरुद्धं दृढ़ प्रदर्शने संलग्नमस्ति। दिल्ल्याः ITO इत्यस्य क्षेत्रस्य समीपे शहीदी पार्क स्थले आम आदमी पार्टी इत्येतेन विरोध प्रदर्शनम् अनुष्ठितम्। अस्मिन् विरोध प्रदर्शने आप इत्येतत् दलीयाः विधायकाः, मन्त्रिणः अथ बहवः कार्यकर्तारः एकत्रिताः आसन्। अथ तत्तद्दलसम्बद्धाः नेतारः अपि एतस्मिन् प्रदर्शने विरोधे सम्मिलिताः आसन्। दिल्ल्याम् आम आदमी पार्टी इत्यस्य विरोध प्रदर्शनक्रमे पंजाब राज्यस्य मुख्यमंत्री भगवंत मान इत्यसौ आशां व्यक्तवान् यत् दिल्ल्याः मुख्यमंत्री केजरीवालः नूतन लहर्या सह एव प्रवर्तन निदेशालयस्य निगडनात् बहिः आगच्छेत् इति।
केजरीवाल बाहर आएंगे और बहुत बड़े इनकलाब के साथ बाहर आएंगे। पूरे देश में लहर फैलेगी। अरविंद केजरीवाल नहीं है, अरविंद केजरीवाल एक व्यक्ति नहीं है, अरविंद केजरीवाल एक सोच है। आप सोच को क्या कर सकते हैं? आम आदमी पार्टी इत्येतस्य दलस्य संयोजिका दिल्ल्याः मुख्यमन्त्रिणः अरविन्द केजरीवालस्य पत्नी च सुनीता केजरीवालः मद्यनीतिगत भ्रष्टाचारप्रकरणे प्रवर्तननिदेशालयस्य निगडनकारणात् अरविन्द केजरीवालस्य अनुपस्थित्यां जनसञ्चारमाध्यमसमक्षमागत्य केजरीवालस्य सन्देशं पठितवती। असौ स्वभर्तुः समर्थनमभिलक्ष्य देशगतां दुर्बलताम् अथ एतत् कारणभूतं बलं प्रति विशेषतः सञ्चेतनार्थम् उक्तवती। भारत के अंदर और बाहर ढेरों ऐसी शक्तियां हैं जो भारत को कमज़ोर कर रही हैं। हमें सचेत रहकर इन शक्तियों को पहचानना है, इन शक्तियों को हराना है। और भारत में ही ढेरों ऐसे लोग हैं, ढेरों ताकतें हैं जो देशभक्त हैं, जो भारत को आगे बढ़ाना चाहती हैं। इन ताकतों के साथ जुड़ना है। केन्द्रीय सूचना प्रसारण मंत्री अनुराग सिंह ठाकुरः अरविन्द केजरीवालमालक्ष्य उक्तवान् यत् अरविन्द केजरीवालस्य मादकद्रव्यश्रेष्ठिभिः अथ मद्यव्यापारिभिः सह कः सम्बन्धः अस्ति, कथमिव प्रत्येकवीथ्यां मद्यापकानां स्थितिः दृश्यते च। शराब आम आदमी पार्टी को कहां तक ले डूबेगी और शराब से इनको क्या क्या फायदा मिला है। शराब के व्यापारियों से, चाहे वो ठेके वाले हो या नकली शराब वाले हो, ये आम आदमी पार्टी का इनसे क्या संबंध है। नशे के व्यापारियों से, शराब के व्यापारियों से, लोगों की जान लेने वाले और राज्य के लोगों को हर मोहल्ले में ठेका खोलने वाले, इनके साथ इस भ्रष्ट आम आदमी पार्टी का क्या रिश्ता है। दिल्ल्याः मुख्यमंत्री अरविन्द केजरीवालः कारागारात् प्रशासनं निभालयेत् इत्येतादृशं वक्तव्यं विरुध्य भाजपा इत्येतस्य दलस्य नेता शाहनवाज हुसैन इत्यसौ अवदत् यत् कारागारतः न प्रशासनं प्रत्युत आततायी समूहमात्रं चाल्यते। सः केजरीवालम् अभिलक्ष्य उक्तवान् यत् मुख्यमन्त्रिपदं प्रति आसक्तिं न सन्धार्य असौ पदात्यागपत्रं प्रदद्यात् इति। भ्रष्टाचारस्य आरोपकारणात् निगडितस्य आम आदमी पार्टी इत्यस्य संयोजकस्य दिल्ल्याः मुख्यमन्त्रिणः अरविन्द केजरीवालस्य च विषये जर्मनी देशस्य विदेशमन्त्रालयस्य टिप्पणीमाश्रित्य भारतेन जर्मनी देशं प्रति स्वकीय दृढविरोधः प्रदर्शितः। भारतस्य आन्तरिकः विषयः एषः इति निरूपयता विदेशमन्त्रालयेन ह्यः जर्मनी देशं प्रति एतस्मिन् विषये प्रबलविरोधः प्रकटितः। भारतेन जर्मनी दूतावासस्य उपप्रमुखः जॉर्ज एन्जविलर इत्यसौ विदेशमन्त्रालयेन सूचितः जातः यत् एतस्मिन् विषये अन्यदेशस्य वक्तव्यं निरर्गलम् एव। विदेशमन्त्रालयेन स्पष्टीकृतं यत् एतादृश्यः टिप्पण्यः अस्माकं न्यायिकप्रक्रियायां हस्तक्षेपः, अस्माकं न्यायपालिकायाः स्वातन्त्र्यस्य दुर्बलीकरणं च इत्येवं दृश्येत इति। विदेशमन्त्री डॉक्टर एस जयशंकरः सिंगापुर, फिलीपीन्स, मलेशिया देशानां चतुर्दिवसीय प्रवासे अस्ति। असौ ह्यः स्वकीय प्रवासस्य प्रथमचरणे सिंगापुरे आसीत्। डॉक्टर एस जयशंकरः सिंगापुरे दक्षिणैशियाध्ययनसंस्थामपि गतवान्, यत्र असौ सर्वान् सम्बोधितवान् अपि। एतस्मिन् अवसरे विदेशमन्त्री वैश्वीकरणस्य विषये अथ च विदेशनीतिः किमर्थं महत्त्वपूर्णा भवति इति सबलं प्रतिपादितवान्। गोरक्षपुरस्य आनन्दनगरस्थ लाल बहादुर शास्त्री स्मारक स्नातकोत्तर महाविद्यालयस्य सभागारे भारत सर्वकारस्य शिक्षा मन्त्रालयस्य भारतीय भाषा समिति द्वारा प्रायोजितायां व्याख्यानमालायाम् आदिशंकराचार्यस्य भारतस्य एकतायाम् अथ तदेकात्मकतायां योगदानम् इति विषयोपरि गहन विमर्शे भाषा साहित्य संस्कृति सम्बद्धाः विद्वांसः, छात्राः, शोधार्थिनश्च संलग्नाः अभवन्। वस्तुतः भारतस्य भाषा विविधतासु सामाजिक सांस्कृतिक भौगोलिक पूजोपासना विविधतासु सत्सु यथा पूर्वं वेदानां सारभूतेन अद्वैत दर्शनेन बौद्धादिमतानां सप्रमाणं खण्डनं विश्लेषणं ततः च वेदमतानुरूपं सरल सुबोध संस्कृत भाषया भारतीयेषु अलौकिकत्वं बोधनं तदा संजातम् अधुना अपि जायमानमस्ति इति अत्र विशेषतः पुनरपि प्रतिपादितं जातम्।
अत्र भारते तावत् अनेकतासु एकता दृष्ट्या आदिशङ्कराचार्यस्य अद्वैतदर्शनस्य अथ च भारतीयभाषासु संस्कृतस्य विशिष्टं स्थानम् अस्ति इत्यपि निरूपितम् अभवत्। एतत् सर्वं तथ्यं मुख्यातिथिरूपेण मुख्यवक्तृत्वरूपेण च विराजमानः आचार्य वैद्यनाथमिश्रः प्रभाविशैल्या उपस्थापितवान्। एतस्मिन् अवसरे विशिष्टातिथिरूपेण विराजमानः आचार्य ब्रजेशपाण्डेयः भारतीयभाषासमितेः लक्ष्यं प्रतिपादितं कृत्वा आदिशङ्कराचार्यस्य व्यक्तित्वं कर्तृत्वं च प्रकाशितवान् इति। वैश्विक संस्कृत मंचस्य अथ माता सुंदरी महाविद्यालय इत्येतस्य संयुक्त तत्वावधाने प्रथमं वैश्विक विदुषी सम्मेलनं दिल्ल्यां सुसम्पन्नम्। सम्मेलनस्य उद्घाटनसत्रे मुख्यातिथिरूपेण केन्द्रीय मन्त्रिपदासीना मीनाक्षी लेखी इत्येषा समुपस्थिता आसीत्। तत्रैव समारोपसत्रे शास्त्रीय नृत्यगुरुः सोनल मानसिंहः समारोपसत्रे उपस्थिता जाता। एतस्मिन् हि विदुषी सम्मेलने संस्कृतिक्षेत्रीयाः विविधाः आचार्याः छात्राः च भारतीय परंपरायां विदुषीणाम् अवदानविषये शोधपत्राणि व्याख्यानानि च प्रस्तुतवत्यः। अयोध्यायाम् 61 संख्याका अखिल भारतीय शास्त्रीय स्पर्धा भव्यतया सम्पन्ना अभवत्। केन्द्रीय संस्कृत विश्वविद्यालयेन प्रतिवर्षम् एषा विशिष्टा शास्त्रीय स्पर्धा आयोज्यते इति सुप्रथितमेव। वस्तुतः संस्कृतभाषायाः अथ च एतद्भाषाश्रितानां शास्त्राणां सर्वथा जनसमक्षं सम्प्रकाशनं भवेत् इत्येव अखिल भारतीय शास्त्रीय स्पर्धायाः विशिष्टं लक्ष्यम्। तावत् एतस्मिन् क्रमे अपि अनेकविधानां शास्त्रीय स्पर्धानाम् आयोजनं जातम्। दशवर्षाणाम् उत्तमयते हि दत्तं तत्र एकः असाधुः प्रिय वीक्षकाः, वार्तावल्याः नूतनाङ्कस्य पुनः प्रसारणम् अद्य प्रातः 7:30 अस्मदीयायां डीडी न्यूज़ वाहिन्यां भवन्तः द्रष्टुं शक्नुवन्ति। सतपस्विन वेशवान् अस्माकं ज्ञान विज्ञानाध्यात्म विकासे यासां भाषाणां सर्वाधिकं योगदानमस्ति तासु संस्कृत भाषा महतां भजते। डीप फेक के माध्यम से चैटबॉट की बात कर रहे हैं हम, आर्टिफिशियल इंटेलिजेंसी की बात, इन तीनों का समन्वित रूप है चैटबॉट। आश्चर्यभूतम ददृश्य चित्रम पटगतम यथा। यमुना पुलिने क्रीडति श्यामोलायां, यमुना पुलिने क्रीडति श्यामोलायां। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।